इदानीं गीतचित्रम् इति कार्यक्रमं शिव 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 एनराद इति नामाङ्कितः कार्यक्रमः अयं। कार्यक्रमस्य अस्य वैशिष्ट्यम् इदं यत् प्रायः अर्धशताब्दात् पूर्वं विद्वांसः चेम्बै वैद्यनाथवर्याः विद्वान् येसुदासवर्यः च अनयोः युगलस्य सङ्गीतसभा प्रावर्तत, यत्र तौ गुरुशिष्यौ शिव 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 एनराद इति कृतेः गानप्रदर्शनम् अकुरुताम्। तत्र अलौकिकम् आलापनं स्वरसञ्चारं च अभूत्। तदानीन्तनस्य गुरुशिष्ययोः गानस्य प्रतिकृतिः इदानीम् अत्र भवति। अस्माकं कलासौरभसंस्थायाः मार्गदर्शकः सङ्गीतछात्राणां महागुरवः काञ्चीकामकोटिपीठस्य आस्थानविद्वांसः कर्णाटकराज्यस्य केम्पेगौड प्रशस्ति पुरस्कृतः विद्वांसः चिन्तलपल्लिः वि श्रीनिवासवर्याः, परं कलासौरभसंस्थायाः प्रमुखः बेङ्गलूरु विद्वान् दत्तात्रिवर्यः, कलासौरभस्य सङ्गीतछात्राणां गुरुः अपि च विद्वान् चिन्तलपल्लिः वि श्रीनिवासवर्याणां शिष्यः, अनयोः युगलगायनं भवति अधुना। तदेव कृतिः शिव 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 एनराद प्रस्तूयते एताभ्याम्। अस्याः सभायाः वाद्यवृन्दम् इदमस्ति। बाहुलीनावाद्ये विद्वान् नरसिंहबाबुवर्यः, मृदङ्गे विद्वान् रविकिरणवर्यः, ढोलवाद्ये विद्वान् गणेशवर्यः, घटवाद्ये विद्वान् श्रीधरराववर्यः, मुखरववाद्ये विद्वान् नटराजवर्यः। एते सर्वेपि घनविद्वांसः सन्ति। सर्वेभ्यः नमः। अनेन युगलगायनेन सह चित्रकलाविदुष्याः श्रीमती निवेदिता आर्यायाः चित्रकलाप्रदर्शनमपि युगपदेव भवति। शिवगानाय सा शिवचित्रं लिखति। इदम् अधिकवैशिष्ट्यम् अस्याः सभायाः यत् शिवनाम श्रवणेन सह शिवदर्शनमपि भवति। रसिकाः आगच्छन्तु, वयं शिवरसम् अनुभवामः। शिवमयो भवतु इयं सभा।